धाता पुरस्ताद्यमुदा जहार शक्रप्रविद्वान् प्रदिशश्च तस्रः तमेवं विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते। सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवम् विश्वं नारायणं देवमक्षरं परमं पदम् विश्वतः परमान् नित्यं विश्वं नारायणगुं हरिम् विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवते पतिं विश्वस्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतम् नारायणं महाज्ञेयं विश्वात्मानं परायणम् नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरं ब्रह्म तत्त्वं नारायणः परः नारायणपरो ध्याता ध्यानं नारायणः परः यच्च किञ्चिज्जगत् सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविगुं समुद्रेन्तं विश्वशम्भुवम् पद्मकोशप्रतीकाशगुं हृदयं चाप्यधोमुखम् अधो निष्ट्यावितस्यान्ते नाभ्यामुपरि तिष्ठते ज्वालमालाकुलं भाति विश्वस्यायतनं महत् सन्ततगुं शिलाभिस्तुलं भक्त्याकोशसन्निभम् तस्यान्ते सुशिरगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम् तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतोमुखः सोऽग्रभुग्विभजन् तिष्ठन्नाहारमजरः कविः तिर्यगूर्ध्वमदशाहीरश्मयस्तस्य सन्तता सन्तापयति स्वं देहमापादतलमस्तकः तस्य मध्ये वह्निशिखः अणीयोर्ध्वा व्यवस्थितः नीलतो यदमध्यस्था विद्युल्लेखे बभास्वरा नीवारशोकवर्तन्ये पीताभा स्वद्यनुपमा तस्या शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्मः स शिवः स हरिस्येन्द्रः सोऽक्षरः परमस्वराट् ऋतगुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः। नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। ॐ शान्ति शान्ति शान्तिः। सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपात् भूमिं विश्वतो कृत्वा अत्यधिष्ठदशाङ्गुलम् पुरुष एवेदगुं सर्वम् यद्भूतं यश्च भव्यम् उतामृतत्वशेषानः यदन्नेनातिरोहते एतावानस्य महिमा अतोच्छायागोश्च पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्य अमृतं दिवे त्रिपादोर्त्वमधै पुरुषः पादोऽस्येह भवात्मनः ततो विश्वञ्चक्रामतो सहसनासने अभि तस्माद्विराडजायत विराजो अधिपुरुषः स जातो अश्चरिश्चत पश्चाद्भूमिमथो पुरः यत्पुरुषेण हविषा देवा इत्यज्ञमतन्वत वसन्तोऽस्यासीराज्यम् ग्रीष्मयुग्मः शरद्धविः सप्तास्यासन् परिधयः त्रिः समिधः कृताः देवा इत्यज्ञम् तन्वानाः अबद्धम् पुरुषम् पशुम्। तं यज्ञं बर्हिषि प्रोक्षन्नो पुरुषं जातमग्रतः तेन देव अयजन्त साक्षात्रयस्त्रये तस्माद्यज्ञाः सर्वतः सम्बुषताज्यम् वसो गुस्तागुश्चक्रे वाजिव्यानो आरण्यान् ग्राम्याश्च ये तस्माद्यज्ञाः सर्वतः अजः सामानि जज्ञरे छन्दागुंसि जज्ञरे तस्मात् अजस्तस्मादजायत तस्मादस्व अजायन्त एके चोभयादतः यावोह जज्ञरे तस्मात् तस्माज्जाता अजामयः। यत्पुरुषं व्यधदुः कतिधा व्यकल्पयन् मुखं किमस्य कौ बाहु पादोपादाभुच्येते ब्राह्मणो अस्य मुखमासीत् बाहो राजन्यः कृतः पूर्वो ततस्य यद्वैश्यः तस्यागुं सोऽग्रो अजायत चन्द्रमा मनसो जातः चक्षोः अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नासीदन्तरिक्षम् श्रेष्ठो जो समवर्तत पद्भ्यां भूमिर्दिशस्तोत्रात् लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन्यदास्ते धाता पुरस्ताद्यमुदा जहार चक्रप्रविद्वान् परिदशरस्रः तमेवं विद्वानमृतैः भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् देहनाकं महिमानः सजन्ते यत्र पूर्वे साक्षादन्ति देवाः अद्धः सम्भूतपृथिव्यैरसाश्च विश्वकर्मणः समवर्तमाधि तस्य त्वस्तावितद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृतयः भवति नान्यः पन्था विद्यतेनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनां परमिच्छन्ति भेदतः यो देवेभ्य आतपते यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्मैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे श्रेष्ठे लक्ष्मीस्य पत्न्योः अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अस्य नो व्यात्तम् इष्टम् मनिषाण अमुम् मनिषाण सर्वम् मनिषाण तच्छंयोरावृणेमहे गातुम् यज्ञाय गातुम् यज्ञपतये दैवे स्वस्तिरस्सुरः स्वस्तिर्मानुषेभ्यः ऊर्ध्वम् जिगातु भेषजम् सन्नो अस्तु द्विपदे चतुष्पदे ॐ शान्ति शान्ति शान्तिः। हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो न आवह ताम आवह जातवेदो लक्ष्मीं वनपगामिनीं यस्या हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपाह्वये श्रीमादेवीं द्विषतां तां सुस्मितां हिरण्यप्राकारां। नारायणि नमोऽस्तु ते, नारायणि नमोऽस्तु ते। ॐ महादेवे च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी।